वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः सर्वाभ्यः स्वागतं सुस्वागतं च व्याहरामि। अधुना प्रथमपत्रस्य विषयः भवति लघुशब्देन्दुशेखरस्य परिभाषा प्रकरणम्। परिभाषा प्रकरणस्य सूत्रद्वयम् आधृत्य विचारः प्रस्तूयते। प्रथमं सूत्रं भवति अलोन्तस्य इति, द्वितीयं सूत्रं भवति ङिच्च इति। एतत् सूत्रद्वयं समाश्रित्य अधुना विचारः उपस्थाप्यते। पाठस्य मुख्यांशाः भवन्ति अलोन्तस्य इति सूत्रार्थविचारः, अस्य सूत्रस्य उदाहरणं च, स्थाने पदानुवर्तनस्य प्रयोजनम्, अन्त्यग्रहणप्रयोजनम्, अल्ग्रहणस्य फलम्, अस्याः परिभाषायाः लिङ्गम् एवं च अस्याः परिभाषायाः प्रवृत्तस्थलम् एवं च ङिच्च सूत्रस्य अर्थः, तस्य सूत्रस्य प्रयोजनम्, अनेकाल्सित् सर्वस्य इति सूत्रस्य अपवादभूतं ङिच्च इति सूत्रं परिभाषायाः अप्रवृत्तिस्थलम्। एते मुख्यांशाः भवन्ति। एतान् विषयान् समाश्रित्य अधुना चर्चा करिष्यते। आदौ अलोन्तस्य इति सूत्रस्य विषये विचारः करिष्यते। अलोन्तस्य इति सूत्रं पाणिनीय अष्टाध्यायी ग्रन्थस्य प्रथमाध्यायस्य प्रथमपादस्य 52तमं सूत्रम्। इदं परिभाषासूत्रं भवति। भवन्तः जानन्ति सूत्रं षड्विधं भवति: संज्ञा, परिभाषा, विधिः, नियमः, अतिदेशः, अधिकारश्च। षड्विधेषु सूत्रेषु इदं परिभाषासूत्रम्। संज्ञासूत्रम् इव परिभाषासूत्रं स्वयं कस्यापि कार्यस्य विधानं न करोति, परन्तु विधिशास्त्रेण नियमशास्त्रेण च साकम् एकवाक्यतां विदधाति। संज्ञासूत्र परिभाषासूत्रयोः मध्ये अयमेव भेदः परिलक्ष्यते यत् संज्ञासूत्रं विधिसूत्रस्य अंगभूतं भवति, परन्तु परिभाषासूत्रं विधिसूत्रस्य अंगं भवति। अतएव परिभाषासूत्रं विधिशेषभूतम् इति कथ्यते। अलोन्तस्य इति सूत्रेण आदेशविषयकाः नियमाः विहिताः। उदाहरणं यथा अष्टाध्याय्याम् एकं सूत्रं वर्तते अतो दीर्घो यञि इति। अनेन सूत्रेण दीर्घादेशः विधीयते। अदन्त अङ्गस्य दीर्घः जयादौ प्रत्ययपरे इत्यर्थः। पठधातोः लट्लकारे उत्तमपुरुषैकवचने पठधातोः मिप् प्रत्यये पठ मि इति अवस्थायां सब्विकरणे पठ मि इति जातम्। पठ इति अकारान्तं भवति। अतएव अंगसंज्ञकस्य पठ इत्यस्य अतो दीर्घ यञि इति सूत्रेण दीर्घः प्राप्नोति। परन्तु अलोन्तस्य इति परिभाषया
अन्त्यस्य पठघटकस्य अकारस्य दीर्घो विधीयते जतोहि अतः इति षष्ट्यन्तं पदं वर्तते। यत्र षष्टिनिर्दिष्टः तत्र अलन्तस्य परिभाषायाः प्रवृत्तिः भवति। अतएव अत्र अंगसंज्ञकस्य पठ इति समुदायस्य स्थाने दीर्घादेशः नैव भवति, केवलं पठघटकस्य अकारस्य दीर्घः विधीयते। अस्य सूत्रस्य अपरम् अपि उदाहरणम् अस्ति। बहूनि उदाहरणानि सन्ति। अधुना अस्य सूत्रस्य अर्थः कः इत्यस्मिन् विषये विचारः करिष्यते। द्विपदात्मकं सूत्रमिदम्। अत्र सूत्रे पदद्वयं वर्तते। अलः इति एकं पदम्, अन्त्यस्य इति अपरं पदम्, अलः इति षष्ट्यन्तं पदम्। अत्र अल् शब्दः प्रत्याहारबोधकः भवति। अयुण् सूत्रस्य अकारम् आरभ्य हल् सूत्रस्थ लकारान्तवर्णवाचकः अयं प्रत्याहारः, अर्थात् अल् प्रत्याहारे सर्वे वर्णाः संगृहीताः भवन्ति। अल् इत्युक्ते सर्वे वर्णाः गृह्यन्ते, परन्तु अत्र अल् शब्दः लक्ष्ये एकस्य एव वर्णस्य बोधकः। किं कारणं? लक्ष्ये सर्वेषां वर्णानां समावेशः भवितुं नार्हति। अतएव केवलम् एकः एव वर्णः तत्र गृह्यते। अतः अस्मिन् सूत्रे पठितः अल् शब्दः वर्णस्य पर्यायः। अलः इति ङसन्तं, तत्रैव अन्त्यस्य इति विशेषणम्। अन्त्यस्य इति अनिर्धारितसम्बन्धार्थिका षष्ठी भवति। अत्र 100 षष्ट्यर्थाः ततोपि अधिकं वा इति पतञ्जलिना उक्तम् अस्ति। अत्र कीदृशी षष्ठी इति विचारप्रसङ्गे अलुन्तस्य इत्यत्र षष्ठीस्थाने इति सूत्रम् अनुवर्तते। षष्ठीपदं तृतीयया विपरिणम्यते। विधीयमानः आदेशः इत्यपि अध्याह्रियते। एवं च स्थानषष्ट्या विधीयमानः आदेशः अन्त्यस्य अलः स्थाने भवति इति सूत्रार्थः सम्पन्नः। एवं प्रकारेण सूत्रार्थः भट्टोजीदीक्षितेन सिद्धान्तकौमुद्यां प्रदर्शितः। षष्ठी स्थाने इति उभयं पदं षष्ठी स्थाने योगा स्थाने अंतरतमः इति सूत्रद्वयात् यथाक्रमम् अनुवर्तते इति चिदस्थिमालाकारस्य वैद्यनाथस्य मतम्। अर्थात् षष्ठी स्थाने योगा इति सूत्रात् षष्ठी पदम् अनुवर्तते, स्थाने अंतरतमः इति सूत्रात् स्थाने इति पदम् अनुवर्तते इति वैद्यनाथस्य मतं भवति। यतोहि षष्ठी स्थाने इति सूत्रे स्थाने योगा इति समस्तपदत्वेन एकदेशस्य स्थानपदस्य अनुवृत्तौ क्लेशो भवति। षष्ठी स्थाने योगा इति सूत्रम् अस्ति। अत्र सूत्रे षष्ठीपदं वर्तते,
स्थाने पदम अपि वर्तते, किन्तु एकस्मात् एव सूत्रात् उभयोः पदयोः अनुवर्तनेन क्लेशः भवति इति वैद्यनाथस्य मतं। यतो हि षष्ठीस्थाने योगा इति समस्तपदं तस्य एकदेशस्य स्थाने इत्यस्य अनुवर्तनं भवितुं नार्हति। अतएव षष्ठीस्थाने योगा इति सूत्रात् षष्ठीपदम् अनुवर्तते, स्थाने अन्तरतमः इति सूत्रात् स्थाने पदम् अनुवर्तते। निर्दिष्टस्य पदस्यापि अध्याहारः तस्मिन्निति निर्दिष्टे पूर्वस्य इति सूत्रं वर्तते। तस्मात् सूत्रात् निर्दिष्टस्य पदस्य अध्याहारः क्रियते। एवं च षष्ठी निर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात् इति सिद्धान्त कौमुद्यामृतौ लिखितेन प्रतिपादितम् अस्ति। अस्य सूत्रस्य किम् उदाहरणम् इत्यस्मिन् विषये अधुना चर्चा क्रियते। अस्य सूत्रस्य उदाहरणं भवति त्यदादीनाम् अह्। त्यदादीनाम् अह् इति सूत्रेण त्यदादिगणपठितानां शब्दानाम् अकारादेशो विधीयते। त्यदादीनाम् इति षष्ट्यन्तं पदमस्ति, अतः त्यदादि शब्दस्य अन्त्यवर्णस्य स्थाने अकारादेशो भवति। यतो हि यत्र षष्ट्यन्तं पदम् अस्ति तत्र अलोन्तस्य इति परिभाषायाः प्रवृत्तिः भवति। अनया परिभाषया केवलं त्यदादि शब्दस्य अन्त्यवर्णस्य स्थाने अकारादेशो भवति। यथा तत् शब्दस्य अन्त्यवर्णः दकारः, तस्य दकारस्य स्थाने अकारादेशो विधीयते। एवं च दिवौत् सूत्रम् अपि अस्य सूत्रस्य उदाहरणं। दिवौत् इति सूत्रेण दिवशब्दस्य औकारादेशो भवति। अत्र जिज्ञासा भवति कस्य स्थाने अयम् औकारादेशः। तत्र विचारप्रसंगे दिवः इति षष्ट्यन्तं पदम्, अतः अलोन्तस्य इति परिभाषायाः प्रवृत्तिः भवति। अनया परिभाषया दिव् शब्दस्य अन्त्यस्य अलः ओकारस्य स्थाने औकारादेशो भवति। एवं च द्यौः इति रूपं सिद्ध्यति। अत्र स्थाने पद अनुवर्तनस्य प्रयोजनम् अस्ति न वा इत्यस्मिन् विषये विचारः क्रियते। यतो हि इतः पूर्वम् अस्माभिः आलोचितं यत् स्थाने पदम् अत्र अनुवर्तते। अस्य अनुवर्तनस्य किं फलं भवति, किं प्रयोजनं भवति। अलोन्तस्य इति सूत्रेण तस्य अवयवषष्टित्वकल्पनात् स्थाने पद अनुवर्तनस्य किं प्रयोजनम् इति अस्माकं मनसि जिज्ञासा उदेति। अतः नागेशेन उच्यते यत् स्थाने इत्यादि किम् इट् तृचः ऋकारात् पूर्वो मा भूत् इति। अस्य नागेशवचनस्य अयमेव आदि आशयो भवति यत् षष्टिविभक्त्या निर्देशेन विधीयमानस्य आदेशमात्रस्य यदि ग्रहणं स्यात् तर्हि भूधातोः तृच् प्रत्यये जाते
भूतृच् इत्यत्र आर्धधातुकस्य इड् बलादेः इति सूत्रेण विधीयमानः इडागमः अनया परिभाषया अन्त्यस्य अलः ऋकारस्य अवयवः स्यात्, अर्थात ऋकारात् पूर्वम इट् स्यात्। एतत्तु अस्माकं न इष्टं भवति, अतएव एतद् वारणाय स्थाने पदम् अनुवर्तते। तर्हि स्थाने पदस्य अनुवर्तनेन किं भवति? न इडागमस्य स्थाने विधीयमानत्वाभावात् इड् विधौ अलोन्तस्य परिभाषा न प्रवर्तते। इट् इत्यत्र टकारः इत्संज्ञकः अनेन अवयवषष्ठी ज्ञायते, न तु स्थाने षष्ठी। यत्र स्थाने षष्ठी तत्रैव अलोन्तस्य परिभाषायाः प्रवृत्तिः भवति, अत्र तु अवयवषष्ठी भवति। अतः आर्धधातुकस्य इति न स्थानषष्ठी, तेन इट् तृचः पूर्वो भवति। एतदेव स्थानपद अनुवर्तनस्य प्रयोजनं भवति इति नागेशेन प्रतिपादितम्। अलोन्तस्य इति सूत्रे अन्त्यग्रहणं पाणिनिना कृतम्। अस्य अन्त्यग्रहणस्य किं प्रयोजनम् एतस्मिन् विषये चर्चा करिष्यते। अलः इति षष्ठ्यैकवचने रूपं भवति, एवं च प्रथमा बहुवचने अपि रूपं भवति। अतः अत्र अलः इति षष्ट्यन्तम् अर्थात ङसन्तं पदम् अथवा प्रथम बहुवचनान्तं जसन्तं पदं भवति इति अस्माकं मनसि प्रश्नः समुदेति। अर्थात षष्ट्यन्तस्य अलः इत्यस्य अत्र ग्रहणं भवति अथवा प्रथमा बहुवचनान्तस्य अलः इत्यस्य ग्रहणं भवति इति अस्माकं मनसि जिज्ञासा समुदेति। सूत्रे अन्त्यस्य इति पदसाहचर्यात् अलः इति षष्ट्यन्तं पदम् इति निर्णयितुं शक्यते, न तु प्रथमा बहुवचनान्तम्। यतोहि अन्त्यस्य इति षष्ट्यन्तं पदम् अस्ति, अतः अलः इत्यस्य अन्त्यस्य इति विशेषणं भवति। तेन अन्त्यस्य अलः स्थाने इत्यर्थः संपद्यते। यदि अलः इति जसन्तं स्यात् अर्थात प्रथमा बहुवचनान्तं स्यात्, तर्हि स्थाने षष्ट्या विधीयमानः अल् रूपः आदेशः अन्त्यस्य स्थाने भवति इत्यर्थः स्यात्। बहुत्वम् अविवक्षितं स्यात्। तथा च अनेकाल सित्सर्वस्य इति सूत्रे अल् ग्रहणं न कर्तव्यम्। अनेकाल आदेशस्य अल् रूपादेशाभावात् एव सर्वादेशत्वं सिद्ध्यति। ततः सूत्रे अन्त्यग्रहणस्य किं फलम् इत्यस्मिन् विषये चर्चा क्रियते। यतोहि अत्र सूत्रे पदद्वयम् अस्ति, अलः इति एकं पदम्, अन्त्यस्य इति एकं पदम्। अन्त्यग्रहणस्य प्रयोजनम् आलोचितम्, अधुना अल् ग्रहणस्य फलविषये चर्चा क्रियते। यदि सूत्रे अलः इति पदस्य उपादानं न स्यात् तर्हि परमविद्वस् शब्दस्य चतुर्थी विभक्तौ एकवचने भ्याम् इति प्रत्यये परमविद्वस् भ्याम्
इत्यत्र वसु स्रंसु ध्वंसु अनडुहाम दः इति सूत्रेण पदस्य इति अधिकारात् विद्वत् इति संपूर्णस्य पदस्य स्थाने दकारादेशः प्राप्तः। अत्र तत्र वसु स्रंसु ध्वंसु अनडुहाम दः इति एकं सूत्रम् अस्ति। अनेन सूत्रेण दकारादेशः भवति। तर्हि कस्य स्थाने दकारादेशः इति जिज्ञासायाम् अत्र पदस्य इति अधिकारो वर्तते। अतः पदस्य इति अधिकारसत्वात् विद्वस् इति यत् पदं तस्य संपूर्णस्य पदस्य स्थाने दकारादेशः प्राप्तः। एतादृशः आदेशः अस्माकं न इष्टः, प्रयोगसिद्धिः अपि नैव भवति। अतएव अत्र अल्पदग्रहणात्, अत्र नाम अलोन्तस्य इति सूत्रे अल्पदग्रहणात् अन्त्यस्य अल्वर्णस्य सकारस्य दकारादेशे परमविद्वद्भ्याम् इति प्रयोगः निष्पन्नः। अयं प्रयोगः अस्माकम् इष्टः। अत्र अल् शब्दः एकवर्णस्य पर्यायः। विद्वत् शब्दे अनेके अलः सन्ति, अर्थात बहवः वर्णाः सन्ति, अनेके वर्णाः सन्ति। अतः अलोन्तस्य इति सूत्रेण अन्त्य अलमात्रस्य सकारस्य स्थाने दकारादेशो भवति इति नियम्यते। एवं च सुनडुद्भ्याम् इत्यत्रापि हकारस्य स्थाने दकारादेशो सिद्ध्यति। पदस्य इति अधिकारात् अन्त्यस्य पदस्य स्थाने दकारादेशः यथा न स्यात् तदर्थं सूत्रे अल्ग्रहणं कृतम्। अल्ग्रहणेन केवलम् एकस्य वर्णस्य स्थाने एव आदेशः विधीयते, सः वर्णः भवति अन्त्यवर्णः। सूत्रस्य नियमप्रकारः कीदृशः इति विचारप्रसंगे अलोन्तस्य इति सूत्रेण नियमद्वयं क्रियते। यथा अलः एव इति एकः नियमः, अन्त्यस्य एवेति द्वितीयः नियमः। अर्थात एकस्य वर्णस्य स्थाने आदेशो भवति, सः आदेशः अन्त्यस्य एव इत्थं नियमद्वयम् अनेन सूत्रेण कृतम्। अस्माभिः उच्यते लिंगवती परिभाषा इति। अलोन्त्यस्य इति एकं परिभाषा सूत्रं भवति। अतएव अस्याः परिभाषायाः किं लिंगम् इति जिज्ञासायां नागेशेन उच्यते यत् अल् समुदायबोधकपदोत्तरं स्थानषष्ठी अस्याः परिभाषायाः लिंगम्। अर्थात यत्र स्थानषष्ठी तत्र अस्याः परिभाषायाः प्रवृत्तिः भवति। किन्तु यत्र अल् समुदायबोधक पदमस्ति ततः तदुत्तरं स्थानषष्ठी भवति अस्याः परिभाषायाः चिह्नं। स्थाने विधीयमानः इति प्रत्याशत्या लभ्यते। एवं च अल् समुदायबोधक पदोत्तरं
यत्र स्थानषष्ठी तत्र अन्त्यस्य अलः इत्यस्य उपस्थितिः भवति। अतः त्यदादिनामः इत्यत्र अल् समुदायोत्तरं स्थानषष्ठी निर्देशात् अन्त्यस्य अलः उपस्थितिः जाता। अर्थात त्यद इति शब्दः भवति, तत्र त्यत् भवतु, तत् भवतु, यत् भवतु, सर्वत्र अल् समुदायोत्तरं तत्र स्थानषष्ठी निर्देशात् अन्त्यस्य वर्णस्य उपस्थितिः जायते। अतएव अन्त्यस्य वर्णस्य स्थाने एव अकारादेशः। तत्शब्दे अन्त्यः वर्णः दकारः तत्र अकारादेशः। एवंच इतो अत् सर्वनाम स्थाने इति सूत्रे अलोन्तस्य परिभाषायाः प्रवृत्तिः न भवति। यतो हि इतः इति षष्ट्यन्तपदेन ईकाररूपस्थानिनः निर्देशात् अल् समुदाय उत्तरोत्वं नास्ति। यद्यपि षष्ट्यन्तं पदमस्ति, किन्तु यत्र अल् समुदायोत्तरत्वं स्थानषष्ठी तत्रैव इयं परिभाषा प्रवर्तते। किन्तु इतोवत् सर्वनाम स्थाने इति सूत्रे यद्यपि इतः इति षष्ट्यन्तं पदं, परन्तु अनेन ईकार रूपस्थानिनः निर्देशात् अल् समुदाय उत्तरोत्तरत्वं नास्ति। एवंच पथ्यादीनाम् अवयवषष्ठीत्वं स्वीकृतम्। अतः अल् समुदाय बोधक पदोत्तराभावात् स्थानषष्ठी अभावात् च यं परिभाषा तत्र नोपतिष्ठते इति निष्कर्षः। परिभाषायाः प्रवृत्तिस्थलं किम् इति विचारः प्रस्तूयते। आदेश विषये एव इयं परिभाषा प्रवर्तते। यतो हि अत्र सूत्रे एचः इघ्रस्वादेशे इति सूत्रात् आदेशे इति अनुवर्त्य प्रथमान्तेन विपरिणम्यते। तथा च स्थाने विधीयमानः आदेशः इति अर्थो लभ्यते। केचन आदेश इत्यस्य अध्याहारं स्वीकुर्वन्ति। अतएव आदेश विषये एव इयं परिभाषा प्रवर्तते, नान्यत्र। आगम विधायक शास्त्रे अस्याः परिभाषायाः प्रवृत्तिः न भवति। इदं सूत्रं स्थाने षष्ठी सूत्रस्य अपवाद सूत्रम्। षष्ठी स्थाने योगा इति सूत्रं वर्तते। तत्र स्थानषष्ठिः तत्र षष्ठी स्थाने योगा सूत्रस्य प्रवृत्तिः भवति। तर्हि अलोन्तस्य सूत्रं किमर्थम्? इदं सूत्रं षष्ठी स्थाने योगा इति सूत्रस्य अपवादभूतं सूत्रं भवति। एवं प्रकारेण अलोन्तस्य सूत्रस्य अर्थः अस्माभिः विचारितः। अधुना अस्य सूत्रस्य यः पाठ्यांशः तस्य संक्षेपेण उपस्थाप्यते। अलोन्तस्य इति परिभाषासूत्रम्। अलोन्तस्य सूत्रेण आदेशविषयको नियमः कृतः। अत्र अल् शब्दः वर्णस्य पर्यायः। अलः इति षष्ट्यन्तं पदं, न तु प्रथमान्तम्। अन्त्यम् इति अनिर्धारित सम्बन्धार्थिका षष्ठी भवति। अन्त्यस्य इति अलः इत्यस्य विशेषणं। स्थानषष्ट्या विधीयमानः आदेशः
अन्त्यस्य अलस्थाने भवति इति सूत्रार्थः। षष्ठी स्थाने च इति पदद्वयम् अनुवर्तते। अन्त्यस्य इति साहचर्यात् अलः इति ङषन्तं न तु यशन्तं पदम्। सूत्रे अलग्रहणात् स्वनडुद्भ्याम् इत्यत्र अन्त्यस्य हकारस्य स्थाने दकारादेशः सिद्धः। अन्यथा संपूर्णस्य पदस्य स्थाने हकारादेशः स्यात्। सूत्रे द्विविधः नियमः भवति। अलः एव अन्त्यस्य एव। स्थाने षष्ठी अस्याः परिभाषायाः लिंगं भवति। आगम विषये अलोन्तस्य परिभाषा नोपतिष्ठते। षष्ठी स्थाने योगा इत्यस्य अपवादभूतम् अलोन्तस्य इति सूत्रम्। अधुना अलोन्तस्य इति सूत्रार्थ विषये विचारः संपन्नः। एवं च यत् द्वितीयं सूत्रं वर्तते ङिच्च इति, तद्विषये विचारः करिष्यते। ङिच्च इति परिभाषासूत्रम् आदेश विषये नियमः क्रियते। एकवर्णात्मक आदेश विषये सूत्रद्वयं पाणिनिना समुपस्थापितम्। यथा अलोन्त्यस्य इति एकं सूत्रं, ङिच्च इति द्वितीयं सूत्रम्। अलोन्तस्य इति सूत्रेण तत्र एकवर्णात्मक आदेश विषये प्रवृत्ति भवति, ङिच्च इति सूत्रस्यापि अनेक वर्णात्मक आदेश विषये अनेकाल्सित् सर्वस्य इति सूत्रं पाणिनिना प्रणीतम्। तत्र विप्रतिषेधे परं कार्यम् इति सूत्रेण पूर्वसूत्रापेक्षया परसूत्रस्य बलवत्वं प्रतिपाद्यते। अतः अलोन्तस्य सूत्रापेक्षया ङिच्च इति सूत्रस्य परत्वात् बलवत्वम् अस्ति। एवं च अलोन्तस्य ङिच्च इति सूत्रद्वय अपेक्षया परत्वात् अनेकाल्सित् सर्वस्य इति सूत्रस्य बलवत्वं स्यात्। परन्तु अत्र ङिच्च इति सूत्रम् अपवादं भवति। अतएव ङिच्च इति सूत्रस्य अपवादत्वात् अनेकाल्सित् सर्वस्य इति सूत्रं बाधते। अर्थात ङिच्च इति सूत्रम् अलोन्तस्य इति सूत्रं बाधते, अनेकाल्सित् सर्वस्य इति सूत्रम् अपि बाधते। परत्वात् अलोन्तस्य इति सूत्रं बाधते, एवं च अपवादत्वात् अनेकाल्सित् सर्वस्य इति सूत्रं बाधते। अस्य सूत्रस्य किं प्रयोजनं? ङिच्च इति सूत्रस्य यत् कार्यं तत्तु अलोन्तस्य इति सूत्रेण एव सिद्ध्यति। अर्थात् ङिच्च इति सूत्रेण अन्त्यस्य अलः स्थाने आदेशः भवति, अलोन्तस्य इति सूत्रेणापि अन्त्यस्य अलः स्थाने आदेशः भवति। अतएव ङिच्च इति सूत्रं किमर्थं पाणिनिना प्रणीतम् इति जिज्ञासा उदेति। अस्याः जिज्ञासायाः निराकरणाय नागेशः समाधत्ते यत् अनेकालार्थम् इदं सूत्रम् इति। अर्थात् अनेकालिङ्गिति अनेकाल्सित् सर्वस्य इत्यनेन सूत्रेण अपवादत्वात् सर्वादेशः स्यात्। अतः तद्वारणाय
ङिच्च इति सूत्रं विरचितम्। यदि ङिच्च इति सूत्रं न स्यात् तर्हि यत्र आदेशः अनेकाल विशिष्टः भवति तत्र अलोन्तस्य इति सूत्रस्य प्रवृत्ति नैव स्यात्। अतएव अनेकाल्सित् सर्वस्य इत्यनेन सूत्रेण सम्पूर्णस्य स्थाने आदेशः स्यात्। अतः तद्वारणाय ङिच्च इति सूत्रं विरचितम्। अर्थात ङिच्च विषये अनेकाल्सित् सर्वस्य सूत्रस्य प्रवृत्तिः निषिध्यते। अस्य सूत्रस्य कः अर्थः इत्यस्मिन् विषये विचारः क्रियते। अत्र सूत्रे पदद्वयम् अस्ति। ङिति इति प्रथमान्तं पदं, च इति अव्ययपदं, व इति यस्य संज्ञित्, वो नाम ओंकारः, इति यस्य श ङित्। अत्र बहुव्रीहि समासः। अलोन्तस्य इति सूत्रात् अलः इत्यस्य च अनुवर्तते। षष्ठी स्थाने योगा इति सूत्रात् स्थाने इत्यस्य अनुवर्तनं भवति। षष्ठी निर्दिष्टः यः ङिदादेशः सः अन्त्यस्य स्थाने भवति। अतएव सिद्धान्तकौमुद्यां लिखितेन प्रतिपादितम् अयमपि अन्त्यस्य एव स्यात् इति सूत्रार्थः। अत्र सूत्रे यः चकारः वर्तते सः चकारः अप्यर्थकः, अपि न पूर्वस्य आदेशस्य समुच्चयो भवति। वस्तुतः अत्र चकारः व्यर्थः, समुच्चये किमपि फलं नास्ति। अधुना अस्माभिः विचारः क्रियते यत् अनेकाल सूत्रस्य अपवादत्व साधनं कथं भवति। अनेकाल्सित् सर्वस्य इति सूत्रस्य अपवादो भवति ङिच्च इति सूत्रम्। अपवाद शब्दस्य कः अर्थः? अपोद्यते, बाध्यते अनेन इति अपवादः। बाहुलकात् हलश्च इति सूत्रेण करणे अर्थे घञ् प्रत्ययो विधीयते। योगरूढोऽपि अयम् अपवाद शब्दः। येन नाप्राप्ते यो विधिः आरभ्यते सो अपवादः। तद्विषये यत्कर्तृक अवश्य प्राप्तिः स उच्छर्गः। अपवादः उच्छर्गस्य बाधको भवति। यत्कर्तृक अवश्यं प्राप्तौ सत्यां यो विधिः यत्शास्त्रम् आरभ्यते स आरभ्यमानो विधिः तस्य अवश्यं प्राप्तस्य बाधको भवति इत्यर्थः। अवङ्गादयः सर्वे ङिदादेशाः अनेकालः एव। तत्र यदा अवङ् आदेशः भवति, अवङ् इत्यत्र ओङ्कारस्य हलन्त्यम् इति सूत्रेण इत्संज्ञा भवति। अतएव अयं ङिदादेशः भवति। अवङ् इति अनेके अलः सन्ति, अतएव अयम् आदेशः अनेकालः। यत्र यत्र ङिच्च इति सूत्रस्य प्राप्तिर्भवति तत्र सर्वत्र अनेकाल्सित् सर्वस्य इति सूत्रस्य नियमेन प्राप्तिर्भवति। तथा च यदि ङित् अनेकालेषु अपि अनेकाल सूत्रं प्रवर्तेत तथा ङिच्च इति सूत्रं व्यर्थं स्यात्। एवं च निरवकाश विधिः अपवादः भवति। यदि सर्वत्र अनेकाल्सित् सर्वस्य इति सूत्रस्य प्रवृत्तिः स्यात् तर्हि ङिच्च इति
सूत्रस्य अवकाशः एव नास्ति, अतएव निरवकाशविधिः भवति। ङिच्च इति सूत्रम् अनेकाल इति सूत्रस्य अपवादः साधितः। अनेकाल सित्सर्वस्य इति सूत्रं जरायाः जरस् इत्यादौ चरितार्थं भवति, अतएव तत्र निरवकाशविधिः भवितुं नार्हति। अस्य सूत्रस्य अवकाशः वर्तते जरया जरस् इत्यत्र। अतः ङिच्च इति सूत्रम् अनेकाल इति सूत्रस्य अपवादः भवति। ङिच्च इति सूत्रस्य किम् उदाहरणं? ङितः अन्त्यादेशस्य उदाहरणं भवति गवाग्रम। गोयुक्त अग्रम इति स्थिते अवङ्स्फोटायनस्य इति सूत्रेण अवङ्गादेशः प्राप्तः, परन्तु अयम् आदेशः कुत्र भवति इति जिज्ञासायाम् अलोन्तस्य इति सूत्रेण अन्त्यस्य अलः स्थाने अवङ्गादेशः प्राप्तः। एवं च अस्य आदेशस्य अनेकाल्त्वात्, अर्थात् अवङ् आदेशः भवति अनेकाल, अतएव अनेकाल सित्सर्वस्य इति सूत्रेण संपूर्णस्य गो शब्दस्य स्थाने अवङ्गादेशः प्राप्तः, किन्तु आदेशः ङित् भवति। अवङ्गित्यस्य अन्त्यः वर्णः यः ओङ्कारः तस्य हलन्त्यम् इति सूत्रेण इत्संज्ञा भवति, अतएव अवङ्गादेशः भवति ङित्। अतः अनेकाल इति सूत्रं बाधित्वा ङिच्च इति सूत्रेण अन्त्यस्य अलः ओकारस्य स्थाने अवङ्गादेशे गवाग्रम इति रूपं सिद्धं भवति। अतएव गो इति संपूर्णस्य पदस्य स्थाने यः अवङ्गादेशः प्राप्तः अनेकाल सित्सर्वस्य इति सूत्रेण तं बाधित्वा ङिच्च इति सूत्रेण अन्त्यस्य वर्णस्य ओकारस्य स्थाने अवङ्गादेशः प्राप्तः, एवं च गवाग्रम इति रूपं निष्पन्नं भवति। ङिच्च इति परिभाषायाः कुत्र प्रवृत्तिः भवति कुत्र अप्रवृत्तिः भवति इति विचारः समागच्छति। अत्र परिभाषायाः किम् अप्रवृत्तिस्थलम् अस्ति इति विषये चर्चा क्रियते। तुयोः तातङ्गाशिष अन्यतरस्याम् इत्यत्र ङिच्च इति सूत्रं न प्रवर्तते। अनेन सूत्रेण लोट् लकारस्य प्रथमपुरुषैकवचने तु इत्यस्य स्थाने तातङ्गादेशः प्राप्तः। तातङ् इत्यस्य ओकारः इत् भवति, अतः अयं ङिदादेशो वर्तते। ङितादेशस्य बहूनि प्रयोजनानि सन्ति, यथा गुणवृद्धिनिषेधः, संप्रसारणम् इत्यादि। अनेक प्रयोजन सद्भावात् ङित्करणस्य चारितार्थ्यात् तातङ् विषये ङित् मंदगत्या प्रवर्तते। अतः अनेकाल सित्सर्वस्य इति सूत्रेण तु इति समुदायस्य स्थाने तातङ्गादेशः सिद्ध्यति। अन्यथा यदि ङिच्च इति सूत्रस्य प्रवृत्तिः स्यात् तर्हि अन्त्यस्य अलः तु उकारस्य एव स्थाने तातङ्गादेशः स्यात्। एवं च अस्माकं लक्ष्यं नैव सिद्ध्येत। भवतु भवतात् इति रूपद्वयम् अस्माकम् इष्टं भवति। अतएव अत्र
ङिच्च इति परिभाषायाः प्रवृत्तिः नैव भवति। अतएव तातङ्गिगीत्करणस्य सावकाशत्वात् विप्रतिषेधात् सर्वादेशः इति भाष्ये पतञ्जलिना प्रतिपादितम्। अस्य अयमाशयो यत् ङिच्च इति सूत्रं न अपूर्वं किन्तु यत्र यत्र ङित्करणस्य अन्यत् फलं नास्ति, ङित्करणं व्यर्थं जातं तत्र अनेकाल् इत्यस्य बाधकं भवति। यत्र ङित्वस्य फलान्तरं वर्तते तत्र अनेकाल् इत्यस्य बाधकं भवितुं नार्हति, बाधकं नैव भवति इति पतञ्जलिना महाभाष्ये प्रतिपादितम्। ङिच्च इति सूत्रस्य तत्र निष्कर्षः भवति। ङिच्च इति परिभाषासूत्रम् आदेशविषये नियमः क्रियते। अनेकालार्थं ङिच्च इति सूत्रं प्रारब्धम् इति नागेशेन प्रतिपादितम्। ङिच्च इति सूत्रम् अनेकाल्सित् सर्वस्य इत्यस्य अपवादो भवति। स्थानषष्ट्या निर्दिष्टस्य स्थाने योः अन्त्यः तस्य ङिदादेशः स्यात् इति सूत्रार्थः लभ्यते। निरवकाशविधिः अपवादः येन नाप्राप्ते यो विधिः आरभ्यते सो अपवादः। तुयोः तातं सूत्रे यं परिभाषा नोपतिष्ठते।